Jai Gurudev students, welcome back to Bhagavad Gita chanting. Let us join our hands for Omkar chanting. अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः. Yes, we are in chapter 5. Observe my pronunciation, then you have to repeat after me. Shloka number 1. Arjuna Vacha. Repeat, children. Sannyasam karmanam Krishna पुनर्योगं च शंससि. संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि. यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्. यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्. Once again, same shloka, shloka number 1. Arjuna Vacha. Sannyasam karmanam Krishna पुनर्योगं च शंससि. यच्छ्रेययेतयोरेकम् तन्मे ब्रूहि सुनिश्चितम्. श्लोक नंबर 2. श्री भगवानुवाच. Repeat, children. संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ. संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ. तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. Once again, same shloka, shloka number 2. Shri Bhagavanuvacha. Sannyasah कर्मयोगश्च निःश्रेयसकरावुभौ.
तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते. Next to shloka number 3. ज्ञेयः स नित्यसन्न्यासी. Repeat children. यो न द्वेष्टि न काङ्क्षति. ज्ञेयः स नित्यसन्न्यासी. यो न द्वेष्टि न काङ्क्षति. निर्द्वन्द्वो हि महाबाहो. सुखं बन्धात् प्रमुच्यते. निर्द्वन्द्वो हि महाबाहो. सुखं बन्धात् प्रमुच्यते. Once again, same shloka, shloka number 3. ज्ञेयः स नित्यसन्न्यासी. यो न द्वेष्टि न काङ्क्षति. निर्द्वन्द्वो हि महाबाहो. सुखं बन्धात् प्रमुच्यते. Yes, next to shloka number 4. सांख्ययोगौ पृथक् बालाः. प्रवदन्ति न पण्डिताः. सांख्ययोगौ पृथक् बालाः. प्रवदन्ति न पण्डिताः. एकमप्यास्थितः सम्यक्. उभयोर्विन्दते फलम्. एकमप्यास्थितः सम्यक्. उभयोर्विन्दते फलम्. Once again, same shloka, shloka number 4. सांख्ययोगौ पृथक् बालाः. प्रवदन्ति न पण्डिताः. एकमप्यास्थितः सम्यक्. उभयोर्विन्दते फलम्. Yes, students, today we practiced shloka number 1, 2, 3 and 4. Okay, we will meet in next session. Jai Gurudev.